नमो मम नाम विकासः। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री महाराजा रणवीर सिंह परिसरस्य शिक्षाशास्त्र विभागाय छात्रः अस्मि। अधुना मम विषयः अस्ति अष्टाङ्गयोगः। अष्टाङ्गयोगदर्शनं महर्षिणा पतञ्जलिना प्रतिपादितमस्ति। तस्य मुख्यग्रन्थः योगसूत्रः इति प्रसिद्धः। अष्टाङ्ग इति शब्दस्य अर्थः अष्टौ अङ्गानि यस्य स। अष्टाङ्गयोगस्य परिभाषा योगश्चित्तवृत्तिनिरोधः। अतः चित्तसंवृत्तीनां निरोधः एव योगः। अष्टाङ्गयोगस्य अङ्गानि यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधि अष्टौ अङ्गानि। यमः यथा सामाजिकनियमाः अहिंसा सत्यम अस्तेयम ब्रह्मचर्य अपरिग्रहः इति पञ्चयमाः सन्ति। एते मानवस्य आचरणं शुद्धीकुर्वन्ति। अधुना द्वितीय एव नियमः। व्यक्तिगतशुद्धये नियमाः शौचं सन्तोषः तपः स्वाध्यायः ईश्वरप्राणिध्यानम् इति पञ्चनियमाः सन्ति। अधुना त्रीणि नम्बर् आसनं। शरीरस्य स्थिरमुखमयि स्थितिः स्थिरसुखम् आसनम् इति सिद्धत्वेन शरीरं स्वस्थं भवति। प्राणायामः श्वास प्रश्वासयोः नियन्त्रणं प्राणशक्तेः सन्तुलनं भवति मनः शान्तिः प्राप्नोति। प्रत्याहारः इन्द्रियाणां विषयेभ्यः निर्वहनं मनः बाह्यविषयेषु न प्रवर्तते। धारणः मनसः एकदेशे एकाग्रता ध्यानस्य पूर्वावस्था अस्ति। ध्यानं निरन्तरम् एकवस्तुनि मनसः प्रवाहः एषा उच्चस्तरीया मानसिकव्यवस्था। समाधि ध्यानस्य परिपाकः यत्र साधकः आत्मनि लीनः भवति एषा मोक्षस्य द्वारमिति कथ्यते। अष्टाङ्गयोगः केवलं शारीरिकव्यायामः नास्ति अपितु एषः सम्पूर्णजीवनपद्धतिः अस्ति। यमनियमाभ्यां नैतिकशुद्धिः आसन प्राणायामाभ्यां शारीरिकमानसिकसन्तुलनं प्रत्याहार धारणा ध्यान समाधिः आध्यात्मिकनेत्रं साधयति। अतः अष्टाङ्गयोगः शरीरस्य मनसः आत्मनः च सम्यक् विकासं करोति। अन्ततः मोक्षप्राप्तये मार्गं दर्शयति इति मम विषयः अस्ति। नमो नमः।